श्रीगणेशाय नमः। अथ श्रीगणेश कवचम्। गौर्युवाच एषोऽति चपलो दैत्यान् बाल्येऽपि नाशयत्यहो अग्रे किं कर्म कर्तेति न जाने मुनिसत्तम। दैत्या नानाविधा दुष्टाः साधुदेवद्रुहः खलाः अतोष्य कण्ठे किञ्चित्त्वं रक्षार्थं बद्धमर्हसि। मुनिरुवाच ध्यायेत् सिंहहतं विनायकममुं दिग्बाहुमाद्ये युगे त्रेतायां तु मयूरवाहनममुं षड्बाहुकं सिद्धिदं द्वापरे तु गजाननं युगभुजं रक्ताङ्गरागं विभुं तुर्ये तु द्विभुजं शीताङ्गरुचिरं सर्वार्थदं सर्वदा। विनायकः शिखां पातु परमात्मा परात्परः अतिसुन्दरकायस्तु मस्तकं सुमुहोत्कटः ललाटं कश्यपः पातु भ्रूयुगं तु महोदरः नयने भालचन्द्रस्तु गजास्यस्तोष्ठपल्लवौ जिह्वां पातु गणक्रीडश्चिबुकं गिरिजासुतः वाचं विनायकः पातु दन्तान् रक्षतु विघ्नः श्रवणौ पाशपाणिस्तु नासिकां चिन्तितार्थदः गणेशस्तु मुखं कण्ठं पातु देवो गणञ्जयः स्कन्धौ पातु गजस्कन्धः स्तनौ विघ्नविनाशनः हृदयं गणनाथस्तु हेरम्बो जठरं महान् धराधरः पातु पार्श्वौ पृष्ठं विघ्नहरः शुभः लिङ्गं गुह्यं सदा पातु वक्रतुण्डो महाबलः गणक्रीडो जानुसङ्घे ऊरु मङ्गलमूर्तिमान् एकदन्तो महाबुद्धिः पादौ गुल्फौ सदावतु क्षिप्रप्रसादनो बाहु पाणि आशाप्रपूरकः अङ्गुलिश्च नखान् पातु पद्महस्तोरिनाशनः सर्वाङ्गानि मयूरेशो विश्वव्यापी सदावतु अनुक्तमपि यत्स्थानं धूम्रकेतुः सदावतु आमोदस्त्वग्रतः पातु प्रमोदः पृष्ठतोऽवतु प्राच्यां रक्षतु बुद्धिः आग्नेयां सिद्धिदायकः दक्षिणाश्यामुमापुत्रो नैरऋत्यां तु गणेश्वरः प्रतीच्यां विघ्नहर्ताव्यात् वायव्यां गजकर्णकः कौबेर्यां निधिपः पायात् ईशान्यामीशनन्दनः दिवाव्यादेकदन्तस्तु रात्रौ सन्ध्यासु विघ्नहृत् राक्षसासुरवेतालो ग्रहभूतपिशाचतः पाशाङ्कुशधरः पातु रजः सत्त्वतमः स्मृतिः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्ति तथा कुलं वपुर्धनं च धान्यं च गृहान् दारान् सुतान् सखीन् सर्वायुधधरः पौत्रान् मयूरेशोऽवतात् सदा कपिलो जादिकां पातु गजाश्वान् विकटोऽवतु भूर्जपत्रे लिखित्वेदं यः कण्ठे धारयेत् सुधिः न भयं जायते तस्य यक्षरक्षः पिशाचतः त्रिसन्ध्यं जपते यस्तु वज्रसारतनुर्भवेत् यात्राकाले पठेद्यस्तु निर्विघ्नेन फलं लभेत् युद्धकाले पठेद्यस्तु विजयं चाप्नुयाद्रुतं मारणोच्चाटकाकर्ष स्तम्भमोहनकर्मणि। सप्तवारं जपेदेतत् दिनानामेकविंशतिं तत्तत्फलवाप्नोति साधको नात्र संशयः। एकविंशतिवारं च पठेत्तावद्दिनानि यः कारागृहगतं सद्यो राज्ञावध्यं च मोचयेत्। राजदर्शनवेलायां पठेदेतत्त्रिवारतः स राजसं वशं नीत्वा प्रकृतिश्च सभां जयेत्। इदं गणेशकवचं कश्यपेन समीरितं मुद्गलाय च ते नाथ माण्डव्याय महर्षये। मह्यं स प्राह कृपया कवचं सर्वसिद्धिदं न देयं भक्तिहीनाय देयं श्रद्धावते शुभं। यस्यानेन कृता रक्षा न बाधास्य भवेत् क्वचित्। राक्षसासुरवेतालो दैत्यदानवसम्भवा। श्रीगणपति देवार्पणमस्तु। गौर्युवाच एषोऽति चपलो दैत्यान् बाल्येऽपि नाशयत्यहो। अग्रे किं कर्म कर्तेति न जाने मुनिसत्तम। दैत्या नानाविधा दुष्टाः साधुदेवद्रुहः खलाः। अतोस्य कण्ठे किञ्चित्त्वं रक्षार्थं बद्धमर्हसि। मुनिरुवाच ध्यायेत् सिंहहतं विनायकममुं दिग्बाहुमाद्ये त्रेतायां तु मयूरवाहनममुं षड्बाहुकं सिद्धिदं। द्वापरे तु गजाननं युगभुजं रक्ताङ्गरागं विभुं। तुर्ये तु द्विभुजं शीताङ्गरुचिरं सर्वार्थदं सर्वदा। विनायकः शिखां पातु परमात्मा परात्परः। अतिसुन्दरकायस्तु मस्तकं सुमुहोत्कटः। ललाटं कश्यपः पातु भ्रूयुगं तु महोदरः। नयने भालचन्द्रस्तु गजास्यस्तोष्ठपल्लवौ। जिह्वां पातु गणक्रीडश्चिबुकं गिरिजासुतः। वाचं विनायकः पातु दन्तान् रक्षतु विघ्नः। श्रवणौ पाशपाणिस्तु नासिकां चिन्तितार्थदः। गणेशस्तु मुखं कण्ठं पातु देवो गणञ्जयः। स्कन्धौ पातु गजस्कन्धः स्तनौ विघ्नविनाशनः। हृदयं गणनाथस्तु हेरम्बो जठरं महान्। धराधरः पातु पार्श्वौ पृष्ठं विघ्नहरः शुभः। लिङ्गं गुह्यं सदा पातु वक्रतुण्डो महाबलः। गणक्रीडो जानुसङ्घे ऊरु मङ्गलमूर्तिमान्। एकदन्तो महाबुद्धिः पादौ गुल्फौ सदावतु। क्षिप्रप्रसादनो बाहु पाणि आशाप्रपूरकः। अङ्गुलीश्च नखान् पातु पद्महस्तोरिनाशनः। सर्वाङ्गानि मयूरेशो विश्वव्यापी सदावतु। अनुक्तमपि यत्स्थानं धूम्रकेतुः सदावतु। आमोदस्त्वग्रतः पातु प्रमोदः पृष्ठतोऽवतु। प्राच्यां रक्षतु बुद्धिः आग्नेयां सिद्धिदायकः। दक्षिणाश्यामुमा पुत्रो नैरऋत्यां तु गणेश्वरः। प्रतीच्यां विघ्नहर्ताव्यात् वायव्यां गजकर्णकः। कौबेर्यां निधिपः पायात् ईशान्यामीशनन्दनः। दिवाव्यादेकदन्तस्तु रात्रौ सन्ध्यासु विघ्नहृत्। राक्षसासुरवेतालो ग्रहभूतपिशाचतः। पाशाङ्कुशधरः पातु। रजः सत्त्वतमः स्मृतिः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्ति तथा कुलं वपुर्धनं च धान्यं च गृहान् दारान् सुतान् सखीन् सर्वायुधधरः पौत्रान् मयूरेशोऽवतात् सदा कपिलो जादिकं पातु गजाश्वान् विकटोऽवतु। भूर्जपत्रे लिखित्वेदं यः कण्ठे धारयेत् सुधिः न भयं जायते तस्य यक्षरक्षः पिशाचतः। त्रिसन्ध्यं जपते यस्तु वज्रसारतनुर्भवेत् यात्राकाले पठेद्यस्तु निर्विघ्नेन फलं लभेत्। युद्धकाले पठेद्यस्तु विजयं चाप्नुयाद्रुतं मारणोच्चाटकाकर्ष स्तम्भमोहनकर्मणि सप्तवारं जपेदेतत् दिनानामेकविंशतिं तत्तत्फलवाप्नोति साधको नात्र संशयः। एकविंशतिवारं च पठेत्तावद्दिनानि यः कारागृहगतं सद्यो राज्ञावध्यं च मोचयेत्। राजदर्शनवेलायां पठेदेतत्त्रिवारतः स राजसं वशं नीत्वा प्रकृतिश्च सभां जयेत्। इदं गणेशकवचं कश्यपेन समीरितं मुद्गलाय च ते नाथ माण्डव्याय महर्षये मह्यं स प्राह कृपया कवचं सर्वसिद्धिदं न देयं भक्तिहीनाय देयं श्रद्धावते शुभं यस्यानेन कृता रक्षा न बाधास्य भवेत् क्वचित्। राक्षसासुरवेतालो दैत्यदानवसम्भवा। श्री गणपति देवार्पणमस्तु। गौर्युवाच एषोऽति चपलो दैत्यान् बाल्येऽपि नाशयत्यहो अग्रे किं कर्म कर्तेति न जाने मुनिसत्तम। दैत्या नानाविधा दुष्टाः साधुदेवद्रुहः खलाः अतोष्य कण्ठे किञ्चित्त्वं रक्षार्थं बद्धमर्हसि। मुनिरुवाच ध्यायेत् सिंहहतं विनायकममुं दिग्बाहुमाद्ये त्रेतायां तु मयूरवाहनममुं षड्बाहुकं सिद्धिदं द्वापरे तु गजाननं युगभुजं रक्ताङ्गरागं विभुं तुर्ये तु द्विभुजं सिताङ्गरुचिरं सर्वार्थदं सर्वदा। विनायकः शिखां पातु परमात्मा परात्परः अतिसुन्दरकायस्तु मस्तकं सुमुहोत्कटः ललाटं कश्यपः पातु भ्रूयुगं तु महोदरः नयने भालचन्द्रस्तु गजास्यस्तोष्ठपल्लवौ जिह्वां पातु गणक्रीडश्चिबुकं गिरिजासुतः वाचं विनायकः पातु दन्तान् रक्षतु विघ्नः श्रवणौ पाशपाणिस्तु नासिकां चिन्तितार्थदः गणेशस्तु मुखं कण्ठं पातु देवो गणञ्जयः स्कन्धौ पातु गजस्कन्धः स्तनौ विघ्नविनाशनः हृदयं गणनाथस्तु हेरम्बो जठरं महान् धराधरः पातु पार्श्वौ पृष्ठं विघ्नहरः शुभः लिङ्गं गुह्यं सदा पातु वक्रतुण्डो महाबलः गणक्रीडो जानुसङ्घे ऊरु मङ्गलमूर्तिमान् एकदन्तो महाबुद्धिः पादौ गुल्फौ सदावतु क्षिप्रप्रसादनो बाहु पाणि आशाप्रपूरकः। अङ्गुलिश्च नखान् पातु पद्महस्तोरिनाशनः। सर्वाङ्गानि मयूरेशो विश्वव्यापी सदावतु। अनुक्तमपि यत्स्थानं धूम्रकेतुः सदावतु। आमोदस्त्वग्रतः पातु प्रमोदः पृष्ठतोऽवतु। प्राच्यां रक्षतु बुद्धिश आग्नेयां सिद्धिदायकः। दक्षिणाश्यामुमापुत्रो नैरऋत्यां तु गणेश्वरः। प्रतीच्यां विघ्नहर्ताव्यात् वायव्यां गजकर्णकः। कौबेर्यां निधिपः पायात् ईशान्यामीशनन्दनः। दिवाव्यादेकदन्तस्तु रात्रौ सन्ध्यासु विघ्नहृत्। राक्षसासुरवेतालो ग्रहभूतपिशाचतः। पाशाङ्कुशधरः पातु रजः सत्त्वतमः स्मृतिः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्ति तथा कुलं। वपुर्धनं च धान्यं च गृहान् दारान् सुतान् सखीन्। सर्वायुधधरः पौत्रान् मयूरेशोऽवतात् सदा। कपिलो जादिकं पातु गजाश्वान् विकटोऽवतु। भूर्जपत्रे लिखित्वेदं यः कण्ठे धारयेत् सुधिः। न भयं जायते तस्य यक्षरक्षः पिशाचतः। त्रिसन्ध्यं जपते यस्तु वज्रसारतनुर्भवेत्। यात्राकाले पठेद्यस्तु निर्विघ्नेन फलं लभेत्। युद्धकाले पठेद्यस्तु विजयं चाप्नुयाद्रुतं। मारणोच्चाटकाकर्ष स्तम्भमोहनकर्मणि। सप्तवारं जपेदेतत् दिनानामेकविंशतिं। तत्तत्फलवाप्नोति साधको नात्र संशयः। एकविंशतिवारं च पठेत्तावद्दिनानि यः। कारागृहगतं सद्यो राज्ञावध्यं च मोचयेत्। राजदर्शनवेलायां पठेदेतत्त्रिवारतः। स राजसं वशं नीत्वा प्रकृतिश्च सभां जयेत्। इदं गणेशकवचं कश्यपेन समीरितं। मुद्गलाय च ते नाथ माण्डव्याय महर्षये। मह्यं स प्राह कृपया कवचं सर्वसिद्धिदं। न देयं भक्तिहीनाय देयं श्रद्धावते शुभं। यस्यानेन कृता रक्षा न बाधास्य भवेत् क्वचित्। राक्षसासुरवेतालो दैत्यदानवसम्भवा। श्रीगणपति देवार्पणमस्तु। गौर्युवाच एषोऽति चपलो दैत्यान् बाल्येऽपि नाशयत्यहो। अग्रे किं कर्म कर्तेति न जाने मुनिसत्तम। दैत्या नानाविधा दुष्टाः साधुदेवद्रुहः खलाः। अतोस्य कण्ठे किञ्चित्त्वं रक्षार्थं बद्धमर्हसि। मुनिरुवाच ध्यायेत् सिंहहतं विनायकममुं दिग्बाहुमाद्ये त्रेतायां तु मयूरवाहनममुं षड्बाहुकं सिद्धिदं। द्वापरे तु गजाननं युगभुजं रक्ताङ्गरागं विभुं। तुर्ये तु द्विभुजं शीताङ्गरुचिरं सर्वार्थदं सर्वदा। विनायकः शिखां पातु परमात्मा परात्परः। अतिसुन्दरकायस्तु मस्तकं सुमुहोत्कटः। ललाटं कश्यपः पातु भ्रूयुगं तु महोदरः। नयने भालचन्द्रस्तु गजास्यस्तोष्ठपल्लवौ। जिह्वां पातु गणक्रीडश्चिबुकं गिरिजासुतः। वाचं विनायकः पातु दन्तान् रक्षतु विघ्नः। श्रवणौ पाशपाणिस्तु नासिकां चिन्तितार्थदः। गणेशस्तु मुखं कण्ठं पातु देवो गणञ्जयः। स्कन्धौ पातु गजस्कन्धः स्तनौ विघ्नविनाशनः। हृदयं गणनाथस्तु हेरम्बो जठरं महान्। धराधरः पातु पार्श्वौ पृष्ठं विघ्नहरः शुभः। लिङ्गं गुह्यं सदा पातु वक्रतुण्डो महाबलः। गणक्रीडो जानुसङ्घे ऊरु मङ्गलमूर्तिमान्। एकदन्तो महाबुद्धिः पादौ गुल्फौ सदावतु। क्षिप्रप्रसादनो बाहु पाणि आशाप्रपूरकः। अङ्गुलीश्च नखान् पातु पद्महस्तोरिनाशनः। सर्वाङ्गानि मयूरेशो विश्वव्यापी सदावतु। अनुक्तमपि यत्स्थानं धूम्रकेतुः सदावतु। आमोदस्त्वग्रतः पातु प्रमोदः पृष्ठतोऽवतु। प्राच्यां रक्षतु बुद्धिः आग्नेयां सिद्धिदायकः। दक्षिणाश्यामुमापुत्रो नैरऋत्यां तु गणेश्वरः। प्रतीच्यां विघ्नहर्ताव्यात् वायव्यां गजकर्णकः। कौबेर्यां निधिपः पायात् ईशान्यामीशनन्दनः। दिवाव्यादेकदन्तस्तु रात्रौ सन्ध्यासु विघ्नहृत्। राक्षसासुरवेतालो ग्रहभूतपिशाचतः। पाशाङ्कुशधरः पातु रजः सत्त्वतमः स्मृतिः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्ति तथा कुलं। वपुर्धनं च धान्यं च गृहान् दारान् सुतान् सखीन्। सर्वायुधधरः पौत्रान् मयूरेशोऽवतात् सदा। कपिलो जादिकं पातु गजाश्वान् विकटोऽवतु। भूर्जपत्रे लिखित्वेदं यः कण्ठे धारयेत् सुधिः। न भयं जायते तस्य यक्षरक्षः पिशाचतः। त्रिसन्ध्यं जपते यस्तु वज्रसारतनुर्भवेत्। यात्राकाले पठेद्यस्तु निर्विघ्नेन फलं लभेत्। युद्धकाले पठेद्यस्तु विजयं चाप्नुयाद्रुतं। मारणोच्चाटकाकर्ष स्तम्भमोहनकर्मणि। सप्तवारं जपेदेतत् दिनानामेकविंशतिं। तत्तत्फलवाप्नोति साधको नात्र संशयः। एकविंशतिवारं च पठेत्तावद्दिनानि यः। कारागृहगतं सद्यो राज्ञावध्यं च मोचयेत्। राजदर्शनवेलायां पठेदेतत्त्रिवारतः। स राजसं वशं नीत्वा प्रकृतिश्च सभां जयेत्। इदं गणेशकवचं कश्यपेन समीरितं। मुद्गलाय च ते नाथ माण्डव्याय महर्षये। मह्यं स प्राह कृपया कवचं सर्वसिद्धिदं। न देयं भक्तिहीनाय देयं श्रद्धावते शुभं। यस्यानेन कृता रक्षा न बाधास्य भवेत् क्वचित्। राक्षसासुरवेतालो दैत्यदानवसम्भवा। श्रीगणपति देवार्पणमस्तु। गौर्युवाच एषोऽति चपलो दैत्यान् बाल्येऽपि नाशयत्यहो। अग्रे किं कर्म कर्तेति न जाने मुनिसत्तम दैत्या नानाविधा दुष्टाः साधु देवद्रुहः खलाः। अतोस्य कण्ठे किञ्चित्त्वं रक्षार्थं बद्धमर्हसि। मुनिरुवाच ध्यायेत् सिंहहतं विनायकममुं दिग्बाहुमाद्ये त्रेतायां तु मयूरवाहनममुं षड्बाहुकं सिद्धिदं द्वापरे तु गजाननं युगभुजं रक्ताङ्गरागं विभुं तुर्ये तु द्विभुजं शीताङ्गरुचिरं सर्वार्थदं सर्वदा। विनायकः शिखां पातु परमात्मा परात्परः अतिसुन्दरकायस्तु मस्तकं सुमुहोत्कटः। ललाटं कश्यपः पातु भ्रूयुगं तु महोदरः। नयने भालचन्द्रस्तु गजास्यस्तोष्ठपल्लवौ जिह्वां पातु गणक्रीडश्चिबुकं गिरिजासुतः। वाचं विनायकः पातु दन्तान् रक्षतु विघ्नः। श्रवणौ पाशपाणिस्तु नासिकां चिन्तितार्थदः। गणेशस्तु मुखं कण्ठं पातु देवो गणञ्जयः। स्कन्धौ पातु गजस्कन्धः स्तनौ विघ्नविनाशनः। हृदयं गणनाथस्तु हेरम्बो जठरं महान्। धराधरः पातु पार्श्वौ पृष्ठं विघ्नहरः शुभः। लिङ्गं गुह्यं सदा पातु वक्रतुण्डो महाबलः। गणक्रीडो जानुसङ्घे ऊरु मङ्गलमूर्तिमान्। एकदन्तो महाबुद्धिः पादौ गुल्फौ सदावतु। क्षिप्रप्रसादनो बाहु पाणि आशाप्रपूरकः। अङ्गुलीश्च नखान् पातु पद्महस्तोरिनाशनः। सर्वाङ्गानि मयूरेशो विश्वव्यापी सदावतु। अनुक्तमपि यत्स्थानं धूम्रकेतुः सदावतु। आमोदस्त्वग्रतः पातु प्रमोदः पृष्ठतोऽवतु। प्राच्यां रक्षतु बुद्धिः आग्नेयां सिद्धिदायकः। दक्षिणाश्यामुमापुत्रो नैरऋत्यां तु गणेश्वरः। प्रतीच्यां विघ्नहर्ताव्यात् वायव्यां गजकर्णकः। कौबेर्यां निधिपः पायात् ईशान्यामीशनन्दनः। दिवाव्यादेकदन्तस्तु रात्रौ सन्ध्यासु विघ्नहृत्। राक्षसासुरवेतालो ग्रहभूतपिशाचतः। पाशाङ्कुशधरः पातु रजः सत्त्वतमः स्मृतिः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्ति तथा कुलं। वपुर्धनं च धान्यं च गृहान् दारान् सुतान् सखीन्। सर्वायुधधरः पौत्रान् मयूरेशोऽवतात् सदा। कपिलो जादिकं पातु गजाश्वान् विकटोऽवतु। भूर्जपत्रे लिखित्वेदं यः कण्ठे धारयेत् सुधिः। न भयं जायते तस्य यक्षरक्षः पिशाचतः। त्रिसन्ध्यं जपते यस्तु वज्रसारतनुर्भवेत्। यात्राकाले पठेद्यस्तु निर्विघ्नेन फलं लभेत्। युद्धकाले पठेद्यस्तु विजयं चाप्नुयाद्रुतं। मारणोच्चाटकाकर्ष स्तम्भमोहनकर्मणि। सप्तवारं जपेदेतत् दिनानामेकविंशतिं। तत्तत्फलवाप्नोति साधको नात्र संशयः। एकविंशतिवारं च पठेत्तावद्दिनानि यः। कारागृहगतं सद्यो राज्ञावध्यं च मोचयेत्। राजदर्शनवेलायां पठेदेतत्त्रिवारतः। स राजसं वशं नीत्वा प्रकृतिश्च सभां जयेत्। इदं गणेशकवचं कश्यपेन समीरितं मुद्गलाय च ते नाथ माण्डव्याय महर्षये। मह्यं स प्राह कृपया कवचं सर्वसिद्धिदं। न देयं भक्तिहीनाय देयं श्रद्धावते शुभं। यस्यानेन कृता रक्षा न बाधास्य भवेत् क्वचित्। राक्षसासुरवेतालो दैत्यदानवसम्भवा। श्रीगणपति देवार्पणमस्तु।